हनुमदष्टकं वीर त्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयञ्चनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुपदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे करारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देवे प्रदातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गुलवाञ्छुजिः हनुमान् दुष्टदलनः सदा विजयतेतरां हनुमदष्टकमेतदनुत्तमं सुकविर्भक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् इति वारणसेय संस्कृत विश्वविद्यालय व्याख्याता पंडितश्री कपिलदेव त्रिपाठिना विरचितं हनुमदष्टकं समाप्तम्।